नमो नमः। अम्, श्रूयते खलु? आं बहु सम्यक् श्रूयते अस्तु, महोदय। बहु मङ्गलं सम्यक्। कुरु। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौद्रार्हन्ति च नैर्महर्षिभिरहरतिमन्तोष्टुयमानोऽप्यगुणो विभ्रुविजयते तरान्। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिपाध्याय पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तचत्वारिंशः पाठः गतपाठः प्रवृत्तः जातः। अस्मिन् सप्तचत्वारिंशे पाठे अस्माभिः सर्वादौ तावत् तत्र सूत्रं पठितं सर्वकूलाभ्रकरीशेषु कषः इति। सर्व कूल अभ्रक अभ्र करीष इत्येतेषु उपपदेषु कर्मभूतेषु सत्सु कषधातोः खच् इति प्रत्ययः भवति कर्तृर्थे इति सूत्रस्य यः अर्थः दृष्टः तदर्थानुसारं तत्र उदाहरणानि क्रमशः इमानि साधितानि। सर्व उपपदे कषधातोः तावत् सर्वं कषः खलः इति पठितम्। कूल उपपदे सति कषधातोः खजन्तम् उदाहरणं तावत् कूलङ्कषा नदी इति पठितम्। अभ्र इति उपपदे कषधातोः उदाहरणं तावत् अभ्रङ्कषो वायुः इति पठितम्। ततः करीष इत्युपपदे सति खजन्तम् उदाहरणं करीषङ्कषा वात्या इति च पठितम्। ततः परं सूत्रान्तरम् अस्माभिः पठितं मेघर्तिभयेषु च इति। मेघ ऋति भय इत्येतेषु सुबन्तेषु कर्मभूतेषु उपपदेषु सत्सु कृधातोः खच् इति प्रत्ययः भवति। तस्मात् मेघं करोतीति मेघङ्करः, ऋतिं करोतीति ऋतिङ्करः, भयं करोतीति भयङ्करः इति इमानि रूपाणि क्रमशः खच् प्रत्ययान्तानि साधितानि। कर्तृर्थे च एषः खच् इति तत्र दृष्टम्। किञ्च समासप्रत्ययविधौ तदन्तविधेः प्रतिषेधः इति यत् संज्ञाप्रकरणे अस्माभिः पठितं तस्य प्रकृतिप्रत्ययविधिकारणात् भयशब्दविषये नाम सर्वेषामपि शब्दानां विषये तदन्तविधिः यः अस्ति तस्य यः निषेधः प्राप्तः सः क्वचित् भयशब्दविषये नापेक्षितः। अतः भयान्ते उपपदे सत्यपि कषधातोः खच् प्रत्ययः सम्भवति इति भाष्य उक्त वार्तिक स्वारस्यम् अत्र सङ्कलय्य अर्थपरतया तद्वार्तिकस्य वार्तिकात् निर्गतं सिद्धान्तम् अत्र उक्त्वा कथितवान्। भयशब्देन भयशब्दे न तदन्तविधिः। अत्र तदन्तविधिः क्षन्तव्यं भयशब्देन तदन्तविधिः नाम भयशब्दः यः अस्ति तेन अत्र तदन्तविधिः भवति। अतः अभयङ्करः इति प्रयोगः तत्र सिद्धः भवति। ततः तत्र अग्रिमं सूत्रमस्माभिः पठितं यत् क्षेमप्रियमद्रेण च इति। तत्र क्षेम इति उपपदे, प्रिय इति उपपदे, मद्र इति उपपदे च एतत् सर्वं कर्मभूतम् उपपदं भवेत्। कृ धातोः अण् इति प्रत्ययः भवति, चकारात् खच् इति च प्रत्ययः भवति। अतः क्षेमङ्करः क्षेमकारः, खचः पक्षे क्षेमकरः क्षेमङ्करः इति, अणः पक्षे यस्मिन् पक्षे खच् न भवति अण् एव भवति तस्मिन् पक्षे क्षेमकारः इति। ततः प्रियं करोति इति प्रियङ्करः, अणः पक्षे प्रियकारः, मद्रं करोति इति मद्रङ्करः, अणः पक्षे मद्रकारः इति इमानि उदाहरणानि तत्र साधितानि। ततः विशिष्टा काचित्
सिद्धान्तचर्चा अपि अत्र अस्माभिः कृता। तत्र उक्तं यत् क्षेमप्रियमद्रेण वा इत्येव सूत्रं भवतु, परन्तु तथा सूत्रं न कृतं। कर्मण्यण इत्यतः अणः अनुवृत्तिरपि सम्भवति, तथापि अणग्रहणं कृतम् इति चेत् तत् किमर्थं तदुक्तं? वा इति वाच्ये अणग्रहणं हेत्वादिषु टः मा भूत् तत्प्रत्ययः यथा न स्यात्, तदर्थं प्रकृते अणः ग्रहणं कृतम् अस्ति। हेत्वादिषु अर्थेषु, हेत्वादयः अर्थाः च अस्माभिः पूर्वं पठिताः एव। ततः उक्तं कथं तर्हि अल्पारम्भः क्षेमकरः इति। उदाहरणं कथं सिद्धं भवेत्? यतः क्षेमङ्करः इति वा क्षेमकारः इति वा उदाहरणं स्यात्। क्षेमकरः इति कथं सिद्ध्येत् इति चेत् कर्मणः शेषत्वविवक्षायां पचाद्यच् न क्षेमस्य करोति इति क्षेमकरः। तत्र नन्दिग्रहिपचादिभ्यः ल्युणिन्यचः इत्यनेन अच् प्रत्ययः सम्भवति। अच् प्रत्यये सति च कर इति तत्र लभ्यते एव, अतः क्षेमङ्करः क्षेमकरः इत्यपि उदाहरणं भवति इति कश्चन विशिष्टः सिद्धान्तः सूत्रकारेण प्रकृते क्षन्तव्य ग्रन्थकारेण प्रकृते उक्तः एषः सिद्धान्तः इति। एतावान् विषयः अस्माभिः पठितः मान्यः। अस्माकं क्रमे एषः तत्र सप्तचत्वारिंशः पाठः प्रवृत्तः। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य अष्टचत्वारिंशः पाठः अस्माकं क्रमे आरब्धः भवति। तदर्थम् इदानीम् अग्रिमं सूत्रं द्रष्टव्यं। गतपाठमादाय भवतां कोऽपि प्रश्नश्चेत् प्रष्टुं शक्यः, अन्यथा मध्ये वा पाठान्तेऽपि शक्यते। अग्रे अधुना सूत्रमस्ति। महोदय तत्र अन्येषु तदन्तविधिः न लभ्यते वा? अन्येषु नैव शब्दे नैव नैव तत्र तद् निषेधः किमपि अस्ति वा तत्र? यतोहि भयङ्करः अभयङ्करः इत्येव तत्र निषेधः तु तत्र वार्तिकेन उक्तः अस्ति, समासप्रत्ययविधौ प्रतिषेधः। ओ, कुत्र अस्ति तत् समास? तद् संज्ञाप्रकरणे येन विधिस्तदन्तस्य इति अत्र वर्तते। सत्यं अपि च भयशब्देन तदन्तविधिः भवति तत् भाष्ये उक्तम् अस्ति, अत्र व्याख्याता अपि कथयति पश्यतु। भयङ्करः तत्तु अस्ति न। इदं च येन विधिः इत्यत्र भाष्ये स्पष्टम् इदम् अत्र उक्तम्। भयशब्देन तदन्तविधिः इति उक्तं आ, स्पष्टतया, अतः तु वदतु तत्र वार्तिकं वा अथ कारिका किम् उक्तवान् महोदय? भाष्ये अथवा भाष्यसिद्धान्तः स्यात् तदा। समासग्रहणे तदन्तविधिः। तद् वार्तिकमस्ति, समासप्रत्ययविधौ तदन्तविधेः प्रतिषेधः। सत्यं समासप्रत्ययविधौ सत्यम्, अस्तु प्रतिषेधः। अस्तु अस्तु। अपि च अन्तिमं यत् अस्ति अल्पारम्भः क्षेमकरः इति। आ, हम्म। तत् विस्मृतं तत्र। अस्तु, पठामि, पुनः पठित्वा पृच्छामि महोदय। अस्तु अस्तु। अग्रे सर। अग्रे सूत्रमस्ति आशिते भुवः करणभावयोः इति। तत्र आशिते इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। भुवः एतत् पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं। करणभावयोः एतत् षष्ठी विभक्तेः द्विवचने भवति, क्षन्तव्यं सप्तमी विभक्तेः द्विवचने भवति। आशिते इति सप्तम्यन्तम् अस्ति, करणभावयोः इत्यपि सप्तम्यन्तम् अस्ति। सप्तमी द्वयमपि भिन्नार्थे वर्तते। आशिते इति उपपदसप्तमी अस्ति, तत्रोपपदं सप्तमी स्थं सप्तमी स्थेन पदेन उपपदस्य बोधः करणीयः इति उक्तमस्ति। कारणभावयोः इति तु विषयसप्तमी अस्ति, निमित्तसप्तमी तु अत्र कापि नास्ति। हा, उपपदनिमित्तसप्तमी अस्ति इति वक्तुं शक्यते आशिते इति। नाम सा च उपपदं च इदं भवति इति च अस्माकं कृते तत्र
तत्रोपपदं सप्तमी स्थम् इत्यनेन सूत्रेण उक्तमेव वर्तते। करणभावयोः इति तु इति निमित्तसप्तमी न भवति, परनिमित्तसप्तमी न भवति। कुतः? व्याख्यानात्। एषा विषयसप्तमी अस्ति। तत्सर्वं व्याख्यानेन निश्चीयते, व्याख्यानं च लक्ष्यानुरोधेन भवति। ततः तत्र कर्मण्यण इति अत्र न सम्बध्यते, कर्मणि इति न सम्बध्यते। यत् साक्षादेव अत्र अर्थौ उक्तौ स्तः। कारणम् इति एकः अर्थः उक्तः, भावः इति च अपरः अर्थः उक्तः। करणं किं भवति इति वयं जानीमः, साधकतमं करणं। भावः इत्यपि वयं जानीमः, व्यापारः अथवा क्रिया इति। अतः अनेन सूत्रेण यः प्रत्ययः करिष्यते खच् इति, सः करणार्थे भावार्थे च भवति, कर्मार्थे न भवति। अतः करणभावयोः इति दलनिवेशेन प्रकृते कर्मण्यण् इत्यतः कर्मणि इत्येतस्य पदस्य अनुवृत्तिः अत्र न भवति, बाधः भवति, न सा अनुवृत्तिः अत्र स्थिता भवति अस्मिन् सूत्रे। तर्हि सूत्र कर्मणि कर्मणि अण् इति न भवति न महोदय, तत्र तु कर्मण् करणे भावे च। हा, तद् कर्मार्थे एतेन प्रत्ययः न भवति। ततः सूत्रार्थः उक्तः आशितशब्दे उपपदे। नाम आशित इति यः शब्दः वर्तते, हम्म, तत्र अशभोजने इति धातोः क्तप्रत्ययान्तः शब्दः सिद्धः भवति आशितः इति। हम्म, तर्हि तादृश आशित इति क्तान्तशब्दः, आशितः नाम भुक्तः, एतादृश क्तान्तशब्दः तत्र आम् सुबन्तभूतः। एकक्षणं। कर्मणि एतस्य सम्बन्धः हा नास्ति नास्ति, अस्तु अस्तु। पश्यन्तु सूत्रार्थं आशितशब्दे उपपदे भवतेः खच् तावदेव। नाम आशितशब्दः यदा उपपदभूतः भवति तदा अपि च सः आशितशब्दः कारणभूतः वा भवेत् अथवा क्रियार्थपरकः वा भवेत् इति अर्थः अस्य। पश्यामः, अर्थः नाम उदाहरणैः स्पष्टः भविष्यति। नाम एषः खच् यः वर्तते सः करणार्थे भावार्थे च भवति। व्याख्यात्र किमपि विस्तरेण उक्तं वा, क्षेमप्रियमद्रेण आशितो भवति, करणे उदाहरति, करणे अर्थे उदाहरति, भावे उदाहरति, करणं भावः च अत्र प्रत्ययस्य अर्थः उक्तः अस्ति इति चिन्तयामि। तथैव अस्ति, करणं भावः च खच् इति प्रत्ययस्य अर्थः उक्तः अस्ति। अस्तु, तर्हि सूत्रार्थः कथं ज्ञातव्यः? आशितः, आशित इति शब्दः यदा उपपदभूतः भवति खलु, तदा तस्मिन् उपपदे सति भूधातोः खच् इति प्रत्ययः भवति इति सूत्रार्थः। अग्रे पश्यन्तु तर्हि उदाहरणं। आदौ करणे अर्थे खच् प्रत्ययः भवति, तदुदाहरति किम्? आशितः भवति अनेन इति। आशितं भवः ओदनः। अत्र पश्यन्तु, ओदनः, आशितं भवः ओदनः। क्षणमेकम्, एषा सङ्ख्या 962। एतत् किञ्चित् स्पष्टं नास्ति अत्र अक्षरम्, अहं स्पष्टं पाठम् एकम् एतदपि अस्ति, अत्र स्पष्टमस्ति वा पश्यामः। अन्यः अपि एकः पाठः अस्ति मम सविधे।
अत्र 62 पृष्ठे पाठः स्पष्टः अस्ति वा पश्यामि। तदेव पठामः, ततः एव पठामः। बहु अग्रे आगतम्। पृष्ठे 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 आ, आ, अत्रापि तथैव अस्ति, दुष्टः पाठः एव अस्ति, त्यज्यताम्, एतदेव पश्यामः। दृश्यते खलु, अत्र अवगमनं भवति खलु। सूत्रस्य अवगमनं सम्यक् नास्ति महोदय, एकवारं पुनः। अक्षराणि यानि लिखितानि तानि दृश्यन्ते वा? मम पार्श्वे पुस्तकमस्ति, तदेव अस्तु, पश्यन्ती तर्हि तु अस्मि। क्लेशः एव नास्ति। अस्तु अस्तु। सूत्रार्थस्य अवगमनं न जातमिति वा? पुनः वदामि, श्रूयते? आं महोदय, न अवगतम्। पुनः वदामि। आशित इति शब्दः यदा उपपदभूतः भवति तदा भूधातोः खच् प्रत्ययः भावार्थे करणार्थे अथवा भावार्थे भवति। इतः पूर्वम् अस्माभिः कृत्प्रत्ययानां कः अर्थः पठितः, कस्मिन् अर्थे कृतप्रत्ययाः भवन्ति इति पठितम्। कर्त्रार्थे भवन्ति इति उक्तं किल? सत्यं, परन्तु अत्र विशेषविधानसामर्थ्यात् अस्तु। आशित इति उपपदे भूधातोः खच् इति कृतप्रत्ययः करणार्थे भावार्थे च भवति इति अवगन्तव्यम्। केन सूत्रेण कर्त्रार्थे भवन्ति कच् प्रत्ययः? तत्तु कर्तरि कृत्, कर्तृकृत्, अस्तु, सत्यम्। कः तु अद् उत्सर्गः। उत्सर्गसूत्रमस्ति। अधुना तत् बाधित्वा कर्मार्थे, करणार्थे अपि च भावार्थे भवति इति उक्तं, कच् प्रत्यय इत्येव विवक्षा अस्ति आम्, किल? तथा अवगतम्। कथं जानीमः तत्र कस्मिन् अर्थे अस्ति इति, भावार्थे तदेव, करणार्थे? तदधुना उदाहरणम् अवगत्य ज्ञातं भविष्यति। अस्तु सूत्रे अस्तु। सूत्रे भवति इति तु सूत्रे साक्षात् उक्तं खलु। अत्र पश्यतु, एतत् पश्यतु, पश्यन्ति अस्ति। हा, करणभावयोः इति उक्तं। करणभावयोः सत्यं करणार्थो भावार्थे भवति इति। सम्यक्। सत्यं सत्यम्, अस्तु। अधुना उदाहरणे नाम करणार्थे खच् भवति तादृशम् उदाहरणम् आदौ कथयन्नस्ति ग्रन्थकारः। किं कथयति पश्यन्तु। आशितः भवति अनेन इति आशितं भवः ओदनः। कोऽर्थः? आशितः नाम भुक्तः, सन्तृप्तः भवति अनेन, केन, केन ओदनेन। तर्हि अत्र आशितं भवः कः अस्ति? ओदनः अस्ति। नाम ओदनं भुक्त्वा कश्चन आशितः नाम भोजितः भवति। हा, भवन्तः अथवा अहं भवतां गृहम् आगतः, तर्हि भवद्भिः मम कृते भोक्तुम् ओदनः दत्तः। ओदनेन, ओदनं भुक्त्वा अहं भोजितः जातः, अर्थात् मम कृते भोजनं भवद्भिः कारितम्। तर्हि अहं भोजनं भुक्त्वा भोजितः भवद्भिः, येन भोजितः सः कः? ओदनः। अतः सः ओदनः आशितं भवः भवति। तत्र आशित इति उपपदे भूधातोः खच्, खचः अवशिष्यते। शप् भू अ गुणः, भो आच एच यावः, भव आशित, भव अतो गुणे आशित भव आशित भव। ततः अरुर्दुषदजन्तस्य मुम् इत्यनेन मुम् आगमे सति आशितं भवः इति प्रयोगः सिद्धः भवति। सम्यक्। तर्हि कथं करणम् अस्ति अत्र? आशितः भवति अनेन इति आशितं भवः। ओदनः कथमत्र करणः अस्ति? कस्यचन कृते भोजनं कार्यते, कश्चन भोज्यते, भोजितः सः नाम तस्य कृते भोजितं, भोजनं कारितं, णिजर्थः तत्र आशितशब्दे। आशितशब्दः णिजन्तात् क्तप्रत्ययान्तः, अशधातोः णिच्, आदिवृद्धि आशी, क्त, आशीत, णेर्णिट् इत्यनेन इकारस्य लोपः
पुनः आर्धातुकस्य डोलादित्येन नीडागमः भवति आशित इति सिद्धं भवति। नाम भोजितः, अश्नाति खादति, आशयति भोजयति, नाम कस्यचित् कृते भोजयति। धातु कः आचार्य? अशभोजने। अश् भोजने, अस्तु। अश्योगः निच् आशियोगः ता आशितः इति भवति महोदय। आ? अश्योगः निच् आशि इति भवति। आशि, ततः तस्म प्रत्यये आशितः आशितः भोजितः इति अर्थः। अस्तु अस्तु। एवं भवति। तत्र तप्रत्यय के कस्मिन् अर्थे अस्ति इति कथं जानीमः? हा, अत्र कर्तृर्थे क्तप्रत्ययः अस्ति, भूते कर्तरि। तत्तु उत्सर्गसूत्रमस्ति वा? हा, इदानीं तदस्ति खलु गत्यर्था कर्मक, गत्यर्था कर्मक श्लिशशीं स्था आ, सव। अस्तु तत्तु भूते, प्रत्यवसानार्थे। यद्यपि तयोरेव कृत्यक्तखलर्थः भावकर्मणोः एव। हा, कर्मणि क्तप्रत्ययः वक्तुं शक्यते खलु। एषः आशितः, मया आशितः, कर्मणि क्तप्रत्ययः सङ्गतिः भवति। यः आशितः सः हाँ हाँ। भोजनक्रियायां कर्म, अतः कर्मणि क्तप्रत्ययः भूते इत्यनेन वक्तुं कोऽपि क्लेशः नास्ति। कर्तरि अस्तु आशितः इत्यस्मिन् कर्मणि तप्रत्ययः अस्ति इति। तत्प्रत्ययः एवम् एवं। आम्, कर्मणि क्तप्रत्ययः। यः भोजितः सः कर्मभूतः भोजनक्रियायाम्। एवम् अस्तु। एवं खलु। मया आशितः इति उक्तत्वा तत्र तु कर्म कुत्र अस्ति? मया इत्यनेन कर्ता अस्ति। मया तु अस्माभिः अथवा मया, मया अहं कर्ता अस्मि। हम्म, तर्हि यथा मया मया ओ मया म, मया मया ग्रामः गतः इति वाक्ये हाँ। कर्मपदं किम् अस्ति? ग्राम ग्रामः ग्रामः। अस्ति। तत्र ग्रामः तस्य क्रियया उक्तत्वात् तत्र प्रथमा श्रूयते। सत्यं। तान्तेन उक्तत्वात् अनुक्तत्वं नास्ति, अतः प्रथमा श्रूयते। मया ग्रामः ग्रामः गतः। गतः, तद्वत् मया हम्म, देवदत्तः भोजितः। मया देवदत्तस्य कृते एवं। भोजनं कारितम् इति। तत्र अहम् अस्मि कर्ता, देवदत्तः भोजनक्रियायाम् अस्ति कर्म। ओ अस्तु अस्तु। विशेषणमस्ति अतः भोजितः। कर्मार् कर्मार्थे प्रत्ययः अस्ति इति आम् आम् वक्तुं आम्। शक्यते। स्पष्टम्। तर्हि नाम आं महोदय। आशितं भवः ओदनः इत्यत्र ओदनः करणभूतः, करणार्थे एव च आशितं भव इति अस्माभिः साधितं। तत् कथं कथं सः अर्थः आगतः, सः विषयः अत्र मुख्यः अस्ति अवगन्तुम्। किमिति? अच्छा, मैक् आन् अस्ति वा भवतः? हरिः ओम्, श्रूयते? हम्म। इदानीं तावत् म- प्रायः दोषेण आन् कृतवान्। अस्तु अस्तु अस्तु, इदानीं तावत् भावार्थे पश्यामः। करणार्थे खच् तु दृष्टः, भावार्थे खचं पश्यामः। तत्र कथयति आशितस्य भवनम्, आशितं भवः इति। अधुना भावः नाम क्रिया, व्यापारः। तर्हि यः आशितः अस्ति अर्थात् भोजितः अस्ति, तस्य भवनं नाम तस्य तत्र विद्यमानता, सत्ता या अस्ति, सा सत्ता अपि अथवा सः व्यापारः अपि अथवा सा क्रिया अपि अथवा सः भावः अपि आशितं भवः भवति। तर्हि आशितं भवः करणभूतः ओदनमपि भवितुमर्हति, आशितं भवः कश्चन व्यापारः अपि भवितुमर्हति आशितस्य भवनं। यथा अहं भवतां गृहे आगतः, भवद्भिः अहं भोजितः, तर्हि अहं तत्र अस्मि। तर्हि मम तत्र अस् धातोः कः अर्थः? सत्ता, अस्भुवि। तर्हि अहं तत्र अस्मि, मम तत्र विद्यमानता एव आशितं भवः इति अस्ति। रूपसिद्धिपूर्वदेव विग्रहे भेदः।
तावदेव आशितस्य भवनम्। तर्हि अत्र षष्ठ्यन्ते आशितस्य इति पूर्वपदे भूधातोः खच् प्रत्ययान्तः विभक्ति लुक् इत्यादिकम् अन्या सर्वापि प्रक्रिया पूर्ववदेव भवति। आशितं भवः इति प्रयोगः सिद्धः भवति। अवगतं वा? हरिः ओम्। चिन्तयन्ती अस्मि महोदय, एकनिमिषः। तत्र षष्ठीविभक्ति कथं भवति? भवनम् इत्यनेन लृडन्तम् इति कारणात् वा? आशितस्य भवनं। भवन भवनम् इत्यत्र कृत् प्रत्ययः अस्ति खलु। ल्युट् ल्युट् अस्ति किल? ल्युट् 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 कृतः हा, कर्तृकर्मणोः कृति। इत्यनेन षष्ठी आश्रितस्य। आम् आम्, तद् द्रष्टुं शक्यते। आश्रितस्य भवनम् इत्युक्ते कर्तरि अर्थः षष्ठी, के? कर्तरि षष्ठी एष। हा, कर्तरि षष्ठी, परन्तु तस्य अर्थः किम् अस्ति? अर्थः किम् अस्ति? क्रिया नाम न, तत्र आश्रितस्य भवनम् इत्युक्ते तत्र यत् भोजनं कृतं तस्य न किम् अस्ति तत् न अवगतं मया। भवनमर्थः बिल्डिङ्ग् इति अर्थः न। भवत्याः गृहं यथा भवनम् एकम् अस्ति तथा न, तत् नास्ति, परन्तु आश्रितस्य भवनम् इत्युक्ते अर्थः। आशितस्य तत्र विद्यमानता। इदानीं जयकृष्णः ब्राह्मणः भवत्याः गृहम् आगतः, भवत्या भोजितं, हाँ, तो कुत्रापि अस्ति, अस्मि अहमिति चिन्तयतु। तर्हि तत्र मम तत्र विद्यमानता एव आशितं भवः, क्रिया भावः तावदेव। भूधातोः कः व्यापारः? सत्तायां, भूसत्तायां। सत्ता इति हम्म, व्यापारः, अथवा सत्यं। भवनम् इति व्यापारः। हाँ, तस्य विद्यमानता एव क्रिया अस्ति तत्र। यथा पचधातोः कः व्यापारः? पाकः। हाँ, विक्लिप्ति अनुकूल व्यापारः। फलं किं? विक्लिप्तिः। हाँ, विक्लिप्ति अनुकूल। भूधातोः तत्र व्यापारः कः? सत्ता, भवनं, सत् विद्यमानता। सत्ता। अस्तु, वाक्ये एकवारं वदतु महोदय, आश्रितस्य भवनम् इति कथं वाक्ये? वाक्यप्रयोगः करणीयश्चेत् यथा हम्म, हम्म, सः तु आशितं भवः। आ, किमिति? न, भवान् आश् मम भवान् मम गृहम् आगच्छति, हा हा भुक्त्वा उपविशति। हा कोऽपि कोऽपि आगत्य भवान् भुक्तवा किल इति पृच्छति। हा। अहं वदामि सः आशितं भवः इति। न न सम्यक् न वा? न न न न न न न न न किञ्चित् अर्थसम्बन्धः अस्ति। सः आशितं भवः यदि इति भवान् वाक्यं करिष्यति तर्हि तत्र तु सः तु कर्ता अस्ति। सः जयकृष्णः आशितं भवः इति यदि वदिष्यति तर्हि सः जयकृष्णः तु कर्ता अस्ति। कर्तुः च विशेषणम् अनुभूयते अत्र किम्? आशितं भवः इति। तर्हि कर्तुः विशेष्यस्य यः अर्थः, कः अर्थः? सः इति विशेष्यपदं यदस्ति, अथवा सः जयकृष्णः इति विशेष्यपदं यद् वर्तते, जयकृष्णः, तस्यैव विशेषणं सः, तस्य अर्थः कः? कर्ता। तर्हि तस्यापि तस्य अन्यद् विशेषणं यदस्ति आशितं भुवः, तस्यापि अर्थः कर्ता एव भविष्यति। कर्तरि तु तत्र प्रत्ययः नास्ति, तत्र तु प्रत्ययः अस्ति केवलं भावे, नाम क्रियार्थे, व्यापारार्थे। तर्हि वाक्यप्रयोगः एवं भविष्यति। जयकृष्णः गृहम् आगतः, आगत्य उपविष्टः, अधुना तस्मिन् प्रकोष्ठे अथवा अस्मिन् आसन्दे जयकृष्णस्य आशितं भवः अस्ति इति प्रयोगः। षष्ठ्यन्ततया अत्र सङ्गतिः भविष्यति। तस्य आशितं भवः अत्र अस्ति कोऽर्थः? भुक्तस्य जनस्य सत्ता अत्र अस्ति, अथवा भुक्तस्य जनस्य विद्यमानता अत्र अस्ति। सत्ताभूतः व्यापारः तत्र अस्ति, विद्यमानता भूतः व्यापारः तत्र अस्ति। सत्ताभूतः व्यापारः नाम सत्ता एव, तस्य विद्यमानता तत्र, तावदेव। अतः सः आशितं भुवः इति न वक्तुं शक्यते। यद्यपि भावे औत्सर्गिकम् एकवचनं नपुंसकलिङ्गता च भवति इति उक्तं, परन्तु क्वचित् लिङ्गं च लोकात् इति उच्यते।
सर्वत्र शास्त्रेणैव लिङ्गस्य नियमः न क्रियते, अतः अत्र पुल्लिङ्गता एव श्रूयते। आशितं भवः, अतः पुल्लिङ्गतां श्रुत्वा एवम् अनुभूयते यत् अत्र सः आशितं भवः इति स्यात्, तथा न। अत्र केवलं क्रिया इति अर्थः एव ग्राह्यः। तर्हि का क्रिया? तां क्रियां तु धातुः ग्राहयति। धातुः कः? भूधातुः। एवं खलु? अवगतं वा, भ्रमाय जातं वा? तर्हि जयकृष्णस्य आश्रितं भवः इति वदामि वा, किं आम् आम् वदामि? आम्। परन्तु तत्र यदि तत् वदामि, वदन्तु। हा, क्षम्यतां महोदय, श्रूयते वा? हा। आं श्रूयते। तर्हि जयकृष्णस्य आश्रितं भवः इति उक्त्वा तत्र करणार्थे अस्ति वा, भावार्थे अस्ति वा इति कथं जानीमः? न न, तदेव इदानीं तद् विग्रहेण ज्ञायते खलु। विग्रहः कथमस्ति? आशितस्य भवनं। भवनम् इत्येव भावार्थः अस्ति खलु अत्र। एवं खलु। आम् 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 यथा आम्। कृधातोः भावः कः? करणम्। भाव नाम क्रिया, तावदेव। अतः आहत्य आशितं भव नाम आशितस्य भव, साक्षात् विग्रहे अत्रापि उक्तम् आशितस्य भवनं। भवनं नाम तस्य सत्ता, विद्यमानता इति। अस्तु अस्तु महोदय, चिन्तयामि, पुनः चिन्तयित्वा। चिन्तयितुम् अत्र किमपि क्लेशः एव नास्ति। न, तत् अवगतं, परन्तु न जाने वाक्येषु कथं प्रयोगं तद् करणीयम्। वाक्यवैचित्र्यम् अस्ति नाम एतादृशाः विशिष्टाः प्रयोगाः, अत्यन्तं व्यावहारिकाः अथवा प्रसिद्धाः प्रयोगाः न, परन्तु वाङ्मये हा, तथा प्रयोगाः सन्ति कुत्रचित्। अतः तत् किञ्चित् नूतनं प्रयोगं, नूतनः प्रयोगः अस्ति इति कारणात् पश्यामि। अस्तु, एवम्। अवगतम् अवगतम् इति भाति, परन्तु एकवारं पठित्वा पुनः भवतां भ्रमः पृच्छामि। एवमेव जायते अत्र भवः पुल्लिङ्गता कथमस्ति। तत्रापि मया किञ्चित् उक्तं यत् सर्वत्र लिङ्गनिर्णयः शास्त्रेण अशक्यः। तत्र स्वयमेव शास्त्रकाराः एव वदन्ति लिङ्गं च लोकात्। लोकात् लिङ्गं यावत् शक्यं शास्त्रेण तत्र नियमनं कृतमस्ति। कोशः अस्ति, नामलिङ्गानुशासनाख्यः कोशः अस्ति, लिङ्गानुशासनम् अस्ति, बहुविधं नियमनं कृतं, तथापि कियद्वा नियमनं करणीयम्। अतः अन्ततः शास्त्रकारैः इदमपि सिद्धान्त्यते लिङ्गं च लोकात्। लोके यथा लिङ्गम् अस्ति तथा स्वीकरणीयं भवति। किं कुर्मः? यतः लौकिकः संस्कृतलोके विद्यमानः प्रयोगः आदौ भवति, व्याकरणं तु पश्चात् अस्ति, सा तु एका कल्पना अस्ति। तत्सत्यं यत् व्याकरणेन भाषा रक्ष्यते, वाङ्मये प्रयोगाः रक्ष्यन्ते, परन्तु महाभाष्यकारः स्वयं कथयति खलु शिष्टाः खलु यत्र प्रमाणं किमष्टाध्याय्या तत्र करिष्यते। अतः एतादृशाः लोके श्रूयमाणाः प्रयोगाः यत्र भावे अपि पुल्लिङ्गता श्रूयमाणा अस्ति एकवचने, अपवादभूताः एव एतादृशाः प्रयोगाः। यद्यपि भावे औत्सर्गिकम् एकवचनं क्लीबता च इत्यपि प्रसिद्धः सिद्धान्तः, क्वचित् एवं भवति। भावेपि क्वचित् पुंलिङ्गता श्रूयते भावं कथयितुं आम् आम् कृदन्तेषु। अतः अत्र पुल्लिङ्ग रामः इति वत् भवः इति श्रुत्वा तत्र पुल्लिङ्गता कथम्, अतः सः आशितं भव इति प्रयोगः भवितुम् अर्हति इति तथा भ्रमः स्यात्, स्वाभाविकः, अहम् अवगच्छामि। परन्तु भवन्तः अत्र सर्वम् आरम्भात् नियमम् अवगच्छन्तः आगताः, अवगन्तुं शक्नुवन्ति। अत्र साक्षात् सूत्रे एव उद्घोषः कृतः अस्ति यत् भावकरणयोः करणभावयोः इति। करणे उदाहरणं दृष्टम्, एषः ओदनः आशितं भवः अस्ति। भावे उदाहरणमस्ति आशितस्य भवनम् आशितं भवः। तर्हि अत्र देवदत्तस्य आशितं भवः अस्ति, कोऽर्थः? देवदत्तस्य विद्यमानता अस्ति इति तावदेव।
अथवा देवदत्तस्य विद्यमानक्रिया काचित् अस्ति, सा का सत्ता। यतः भूधातुना सैव क्रिया अत्र, सः एव व्यापारः अत्र बोध्यते। अतः एवं खलु। स्पष्टं चेत् अग्रे गच्छामः। आम् आं महोदय, हा, कृपया। अस्तु। खच् प्रत्ययस्य सन्दर्भे इतोपि महत्प्रकरणं खचः वर्तते, तथा अग्रिमं सूत्रं वर्तते। संज्ञायां भृतृवृजिधारि सहितविदमः इति। अपि च भवन्तः जानीयुः अपि प्रायशः कृदन्तप्रकरणं अष्टाध्याय्यः क्रमानुरोधेनैव भट्टोजिदीक्षितेन व्याख्यातम् अस्ति। प्रायशः 99% कृदन्तप्रकरणम् अष्टाध्यायीक्रमानुसारमेव अस्ति। आम् आम् तद्धितप्रकरणं तु सर्वमपि अष्टाध्यायी, चतुर्थः पञ्चमः अध्यायः च अष्टाध्यायीक्रमेणैव अस्ति। प्रत्ययाः अपि अष्टाध्यायीक्रमेणैव उक्ताः वर्तन्ते। अस्तु। किमन्यः अत्र संज्ञायाम् इति सप्तम्यन्तं भवति। एषा अपि विषयसप्तमी अस्ति, उपपदसप्तमी अपि नास्ति, न च परनिमित्तसप्तमी अस्ति। विषयसप्तमी अस्ति। ततः भृतृवृजिधारिसहितपिदमः एतत्तु पञ्चम्यन्तं भवति, समाहारद्वन्द्वात् पञ्चमी विभक्तेः एकवचनान्तं भवति। भृच तृच, वृजिश्च धारिश्च सहिश्च तपिश्च दं च, एतेषां समाहारद्वन्द्वे भृतृवृजिधारिसहितपिदं, तस्मात् भृतृवृजिधारिसहितपिदमः एवम् इतरेतरयोगद्वन्द्वात् पदात् पञ्चम्यन्तमिदम्। अन्याः अनुवृत्तयः पूर्वदेव। कर्मण्यण इत्यतः कर्मणि, सुपि स्त इत्यतः सुपि, प्रियवशवदः खच् इत्यतः खच्, धातोः प्रत्ययः परश्चेते अधिकाराः यथा पूर्वं सम्बद्धाः अत्रापि भवन्ति। सूत्रार्थः स्पष्टत्वात् ग्रन्थकारेण न दत्तः, अस्माभिः स्वयं कल्पनीयः। सा च कौमुदीकारस्य शैली भवति। कौमुदीग्रन्थस्य तत्र एका अल्पता अपि एषा भवति, नाम क्रमेण यः पठति सः एव सूत्रार्थं ज्ञातुं शक्नोति। अत्र काशिकायां तथा नास्ति। काशिकायां तु सः समग्रं सम्पूर्णं सूत्रार्थं तत्रैव कथयति। कौमुदीकारः तु स्पष्टम् इति उक्त्वा अग्रे गच्छति। अस्तु। तत्र तर्हि कोऽर्थः नाम सुबन्तभूतं यत्किमपि उपपदं यदि भवति तर्हि तादृश उपपदे सति भृ तृ वृजि धारि सहि, धारि इति ण्यन्तः धातुः उदाहरणे स्पष्टी भविष्यति। सहि, सः धातुः इका निर्देशः कृतः अस्ति। तपि एतस्यापि इक् प्रत्ययेन निर्देशः कृतः अस्ति। अपि च दम्, एतेभ्यः धातुभ्यः खच् प्रत्ययः भवति, परन्तु संज्ञायां गम्यमानायाम्। संज्ञा च नाम का इति वयं जानीमः। आख्या, अभिधानम्, तर्हि एकम् एकं धातुं स्वीकृत्य वयम् उदाहरणानि साधयामः। भृधातुं स्वीकुर्मः। बुभ्रियभरणे इत्याख्यः अत्र धातुः भवति, भृ इति अवशिष्यते। आम्। विश्वं बिभर्ति इति विश्वम्भरः इति विग्रहपूर्वकं तत्र प्रयोगः दर्शितः, उदाहरणं दर्शितम्। बिभ्रिय धारणपोषणयोः इत्युक्तं खलु, नाम विश्वं बिभ्रति नाम विश्वस्य धारणं करोति, विश्वस्य पोषणं च करोति यः, सः ईश्वरः अथवा यः कोऽपि, यस्य तावत् सामर्थ्यम् अस्ति यः विश्वस्य धारणं कुर्यात्, पोषणं वा कुर्यात्, सः विश्वम्भरः भवति। तत्र विश्व इति उपपदे सति भृधातोः खच् तस्य इति अवशेषः, धातोः गुणः सार्वधातुकार्धातुः विश्वभर। ततः अरुर्द्विषदजन्तस्य मुम् इत्यनेन खिदन्ते भर इति शब्दे परे मुमार्थ विश्वम्भरः इति प्रयोगः सिद्धः भवति।
मन्ये स्पष्टः स्यात्। स्त्रीलिङ्गे विश्वम्भरा इति साधितम्। किमपि नास्ति तत्र। अजाद्यतष्टाप् इत्यनेन सूत्रेण तत्र टापि सति विश्वम्भरा इति प्रयोगः सिद्धः भवति। महोदय तत्र पृथिव्याः अपि नामसु एकं नाम विश्वम्भरा भवति। वदतु महोदय। क्षम्यतां तत्र संज्ञायाम् इति उक्तत्वात् का संज्ञा तत्र प्रतीयते? विश्वम्भरः सत्यं संज्ञा चेत् तर्हि कस्यचन नाम एव भवति, ईश्वरस्य कृते एव भवति। अस्तु अस्तु ओ स अपि च वाङ्मये समाना एव संज्ञा भिन्नेभ्यः जनेभ्यः उक्तः भवितुम् अर्हति, उक्तः भवितुम् अर्हति। शिवस्य नाम वेदे विश्वम्भरः इति श्रूयते। पुनः विश्वम्भरा इति पृथिव्याः नामसु तत्र पर्यायशब्दः पठ्यते कोशादिषु। अतः संज्ञाशब्दः एषः वर्तते। समीचीनम्। इदानीं तृ धातोः खजन्तम् उदाहरणमस्ति। रथं तरन् साम। अत्र अत्यन्तं विशिष्टः एकः विचारः अस्ति। अहं प्रायशः पूर्वमपि सामान्यतया वदन् भवामि अन्यासु कक्षासु अपि। अत्र अद्य सप्रमाणम् उपस्थितं भवति। विचारः एषः यत् संज्ञाशब्देषु प्रकृतिप्रत्यययोः अर्थः संज्ञावन्तं जनम् अनुसरेदेव इति न भवति। सर्वत्र न भवति, क्वचित् भवति, सर्वत्र न भवति। तदर्थमेतद् अवगन्तव्यम्। इतोपि स्पष्टं भविष्यति। रथेन तरतीति रथन्तरं साम। साम वेदस्य कश्चन भागविशेषः अस्ति, तत्र रथन्तरम् इत्युच्यते। इदानीम् अत्र जिज्ञासा जायते, साम्नः कः सः भागः यः रथेन तरणं करोति भोः? किं तत्र मन्त्राः सन्ति, ते मन्त्राः रथे उपविश्य तरणं कर्तुं शक्नुवन्ति वा? तथा नास्ति। तदेव दीक्षितः अत्र विस्तरेण बोधयन् अस्ति। आदौ तु उदाहरणं किं साधनं? रथन्तरं। तच्च रथेन तरति इति विग्रहे रथ इति उपपदे तत्र तृ प्लवनसन्तरणयोः इति धातोः खच् प्रत्ययः भवति। धातोः गुणः अर् इति। रथ तारा अरुद्विषन्तस्य मुम् इत्यनेन मुम् रथ मु तर मकारस्य अनुस्वारः परसवर्णः नकारः रथन्तर इति सिद्धं भवति। तत्र कथयति इह रथेन तरति इति व्युत्पत्तिमात्रं तावदेव, न त्ववयवार्थानुगमः। रथन्तर इति शब्दस्य के अवयवाः पुरतः आगताः? रथ, टा, तृ धातुः, पुनः खच् प्रत्ययः। एतेषां सर्वेषामपि ये अर्थाः सम्भवन्ति व्याकरणदृष्ट्या, ते नात्र अनुसरन्ति। किमर्थम्? तथा परम्परा अस्ति। संज्ञाशब्देषु प्रकृतिप्रत्ययविभागकल्पना केवलं शब्दस्य साधनाय, तत्र कः शब्दः अस्ति तस्य मूले कः धातुः अस्ति इति कथनाय, तेषाम् अवयवानाम् अर्थः तत्र सम्बद्धः न भवति। इदानीं चक्रयुक्तः यः रथः भवति तस्य अर्थः न अत्र स्वीक्रियते। त्रिधातुः अपि रथन्तरशब्दस्य अवयवः अस्ति, तस्य तरणार्थः अत्र न स्वीक्रियते। सम्यक्। एवम् एतैः अवयवैः सह रथ इति उपपदेन पुनः त्रिधातुना सह खच् प्रत्ययेन कश्चन विशिष्टार्थः उत्पाद्येत, सः अपि अर्थः अत्र न सम्बध्यते। न च रथेन तरणं सम्भवति। आचार्य आम्। अनुगमः इत्यनेन न आचरन्ति इति अर्थः वा? किमिति? अनुगमः तद् वदामि वदामि। नाम रथेन न च तरणं सम्भवति।
रथः जले गमिष्यति तर्हि डुबुक्, जले निमग्नता भविष्यति। अद्यतनकाले कोऽपि थर्मोकोल् रथः निर्मास्यति यदि, तर्हि अपि तरणं कुत्र भविष्यति? तत्र यन्त्रं बहुविधं स्थापनीयं भविष्यति। तत्तु तर्हि रथः इति न उच्यते, सः तु जलपोतः एव भविष्यति। जलपोतः नाम समुद्री जहाज, शिप् किमपि वदन्ति वा आङ्ग्लेन, वोट्, हा। तर्हि एतत् व्युत्पत्तिमात्रमुच्यते। रथेन तरति इति विग्रहः केवलं व्युत्पत्तिमात्रत्वेन उच्यते, व्युत्पत्तिप्रदर्शनं तावदेव। व्युत्पत्तिप्रदर्शनं नाम तत्र किम् उपपदं, कः धातुः, कः प्रत्ययः, तावदेव। अवयवार्थानुगमः तु न भवति। नाम अवयवानां यः अर्थः अस्ति तस्य अनुगमः, नाम पश्चात् अवगमः न भवति। पश्चात् तादृशः बोधः अत्र सम्बद्धः न भवति। नाम एवं रथेन तरति इति विग्रहः प्रदर्शितः, पश्चात् एवम् अवगमनम्। अरे सामवेदस्य तादृशः कोऽपि भागः यः तरणं करोति रथेन, एतादृशस्य अर्थस्य अनुगमः नाम पश्चात् अवगमनम् अत्र न भवति। एतादृशी व्यवस्था संज्ञाशब्देषु अवगन्तव्या। एकवारं व्याकरणविषयस्य अहं केरले प्रोजेक्ट् करोमि स्म, गीता भगवद्गीतायाः। काचित् महिला मया साकं बहु विवादं कृतवती। भोः, संज्ञाशब्दानां तु व्युत्पत्ति एव न सम्भवति। भगवद्गीतामादाय अस्माभिः मया एकः कोशः निर्मितः अस्ति चिन्मयविश्वविद्यापीठे। तत्र काचित् महिला अपि कार्यं करोति स्म। सा मया सह बहु वादं कृतवती। अहं तथा न वदामि, नाम कस्यापि निन्दनं न करोमि अत्र। सापि व्याकरणविदुषी एव। बहु वादं कृतवती। किं नाम संज्ञाशब्देषु प्रकृतिप्रत्ययविभागः एव न सम्भवति, न असम्भवः। अतः भवान् गीतायाम् आगताः ये शब्दाः नचिकेतानः, अर्जुनः, एतादृशान् शब्दान् तत्र केवलम् एवमेव लिखतु, नचिकेता, नचिकेताः, नच नचिकेतः, नचिकेतस् शब्द, क्षन्तव्यं, नचिकेता, नचिकेतस, नचिकेतस, नचिकेतस् शब्दः अस्ति, सुप्रत्यये नचिकेताः इति सिद्धं भवति। एतावदेव लिखतु। नचिकेत शब्दस्यापि पुनः भवान् तत्र प्रकृतिप्रत्ययं सर्वं न प्रदर्शयतु, वृथा कार्यमस्ति। मया उक्तं मान्याय तथा न भवति। संज्ञाशब्देषु अपि प्रकृतिप्रत्ययविभागः भवति, परन्तु क्वचित् संज्ञाशब्देषु अवयवार्थानाम् अनुगमः भवति, क्वचित् न अपि भवति इत्यत्र शास्त्रं प्रमाणं भवति। तदा एषः विषयः मया पठितः अस्ति, परन्तु एतं विषयम् न स्मृतवान्। परन्तु एतादृशं समाधानम् अन्यत्र एकम् अस्ति, तद् दर्शयामि। तदहं महोदयायै दर्शितवान्। अत्र पश्यतु, उणादयो बहुलम् इति सूत्रे भाष्यकारेण स्वयम् उक्तम् अस्ति। एकक्षणं दर्शयामि। उणादयो बहुलम् नाम संज्ञाशब्देषु वयं प्रकृतिप्रत्ययविभागं कल्पयितुं शक्नुमः इत्यत्र महाभाष्यकारः कथयति। पश्यन्तु, एतत् मया कदाचित् कस्याञ्चित् कक्षायां पूर्वमपि भवतां कृते प्रदर्शितं। पश्यतु, संज्ञासु धातुरूपाणि प्रत्ययाश्च ततः परे, नाम संज्ञासु यानि धातुरूपाणि भवन्ति ततः परे प्रत्यय, नाम संज्ञाशब्देषु धातुरूपाणाम् अपि च प्रत्ययानां कल्पना कर्तुं शक्यते। कार्याद् विद्यात् अनुबद्धम् एतत् शास्त्रम् उणादिषु, नाम उणादिप्रत्ययानां तत्र कल्पना कर्तुं शक्यते, प्रकृतिप्रत्ययविभागः कर्तुं शक्यते। अतः एतादृशं, हरि ओम्, ते मैक् कृपया ओफ् म्यूट् करोतु महोदय, करोमि, का शारदा अस्ति एषः? भगिन्याः। अस्तु।
कृतवान्। तर्हि एतादृशानां भाष्याणां सिद्धान्तान् पुरस्कृत्य अत्र एवम् अस्माभिः वक्तुं शक्यते। तदा मया भाष्यस्य प्रामाण्यं तत्र प्रदर्शितं। न न, भाष्यस्य अत्र एवम् अभिप्रायः न, तथा अभिप्रायः नास्ति। परन्तु एतत् तदा पठितमस्ति, सर्वे विषयाः सर्वदा बुद्धो न भवन्ति। दीक्षितस्य एतद् एकत्र न, बहुत्र अस्ति एतादृशी चर्चा। मया तु सर्वं पाठितम् अस्ति, अतः स्मरणे भवति। कुत्र भवति इति कदाचित् स्मरणं भवति, परन्तु तादृशः विचारः अस्ति इति तु निश्चयेन स्मरणे भवति। पश्यन्तु, सम्यक् उक्तं, न साक्षात् उक्तमस्ति, अवयवार्थानाम् अत्र अनुगमः न भवति। तथापि अहं तु तर्हि तत्र भगवद्गीताकोशः यः मया लिखितः अस्ति, तत्र मया संज्ञाशब्दानामपि प्रकृतिप्रत्ययविभागः प्रदर्शितः अस्ति। प्राक्कथने च उक्तम् अस्ति, प्राक्कथने एतदपि भाष्यप्रामाण्यमपि दत्तमस्ति तत्र उपोद्घाते, यत् अस्माभिः अस्मिन् ग्रन्थे संज्ञाशब्दानामपि प्रकृतिप्रत्ययः परिकल्पितः अस्ति। क्वचित् तत्र अवयवार्थानुगमः भवति, क्वचित् न भवति इति सर्वं तत्र मया प्रतिपादितम् अस्ति। अतः अस्तु, एवं यदा क्रमशः पठन्तः भवामः तर्हि एवं प्रवृत्ताः विषयाः कदाचित् स्मर्यन्ते, पुनः भविष्यकालार्थम् इतोपि दार्ढ्यं भवति। इदानीं अहं कदापि न विस्मरिष्यामि यत् संज्ञायां भृतृधारिपरिचपितमः इति सूत्रे एवं रीत्या संज्ञाशब्देषु प्रकृतिप्रत्ययविभागः नाम अवयवार्थानुगमः न भवति, परन्तु प्रकृतिप्रत्ययः तु प्रकृतिप्रत्ययविभागस्तु प्रदर्शितुं शक्यते इति एवं रीत्या अत्र अवगन्तम्। अवगतं मान्यः? आं महोदय, अस्तु स्पष्टमस्ति। अस्तु मान्यः। तथापि संज्ञाशब्दानां यदि प्रकृतिप्रत्ययविभागं तत्रैव बोधः भवति, संज्ञाशब्दस्य अर्थः बोधः भवति। किमिति तथापि स न, संज्ञाशब्दाः अपि तत्र अर्थं द्योतयन्ति किल, अतः नाम प्रकृतिप्रत्ययाः तत्र संज्ञा यदि कृष्णः इति, अवयवार्थानुगमः भवति। हा, क्वचित् कृष्णः भवति। इति स्वीकुर्मः, कर्षयति इति कृष्णः इति अतएव वदामि, अतः अतएव सिद्धान्तः एषः क्वचित् भवति क्वचित् न भवति इति अस्ति। एवं क्वचित् भवति क्वचित् न भवति, सत्यं सत्यम्। एवमस्ति। ततः त्रिधातु अग्रे अग्रिमकक्षायां स्वीकुर्मः वा महोदय? अग्रे एवं कः समयः अग्रिमकक्षायां जातः? अस्तु, हा, सत्यं 7। सत्यम्, अस्तु अस्तु अस्तु, तत्र एतत् सूत्रं प्रचलति एव। तत्र पतिं वरा कन्या इत्यतः वयम् अग्रिमे पाठे पठिष्यामः। आम् आम्। अद्यतनपाठस्य मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृद्वन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्जिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य 48 एष पाठः पूर्वकृदन्तप्रकरणस्य अस्य अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः।